श्रीगुरुभ्यो नमः। हरिः ओम्। अथ पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषशिवतमा शिवं बभूवते धनुः शिवा शरव्याया तपतया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिखाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाभिनश्यतागुं रयिः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरचिरुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पद्दितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं सूरिणः। ॐ नमो भगवते रुद्राय ॐ पूर्वमुखाय नमः। भूर्भुवस्सुवः ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभ्रवराञ्जनद्युतिरिवं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंष्ट्राङ्कुरम् सर्पप्रोतकपालसुक्तिसकलव्याकीर्णसच्चेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ शिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाधिभवे भवस्वमां भवोद्भवाय नमः। प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्राधिमरुद्गणैस्थितिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः। ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमथनाय
नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणरसंसक्तकरुणोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ भूर्भुवस्सुवः ॐ यम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यम् ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां शर्वो ह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान्नीललोहितः ऊर्ध्वेति लोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभासन्तमया गिरिशन्ताभिशाकशीः शिखायै नमः अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधीतेषागुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः अगं सत्सुषिषद्वसुरन्तरिक्षसद्दोता वेदि सदतिदुर्दुरो न सतो नु सद्वरसदुतसद्योमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो ब्रुवोर्मध्याय नमः त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता आतु नेत्राभ्या नमः नमस्रुत्याय च पत्याय च नमः खाट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च कर्णाभ्या नमः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्या नमः अवतत्यदनुस्त्वगुं सहस्राक्षशितेषु धे निशीर्यशल्यानां मुखा शिवो नः सुमना भवामुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मीडिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजाम् उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तमयाय मृडया मणिबन्धाभ्या नमः एतेर्दानि प्रचरन्ति सुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्या नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्म मां भवोद्भवाय नमः अङ्गुष्ठाभ्या नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्या नमः अघोरेभ्योऽधघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्या नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्या नमः
ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों कनिष्ठिकाभ्यां नमः। नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः। करतलकरपृष्ठाभ्यां नमः। नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमः। पृष्ठाय नमः। नमस्तक्षभ्योर्दकारेभ्यश्च वो नमः। कक्षाभ्यां नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः। पार्श्वाभ्यां नमः। विद्यं धनुः कपर्धिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आभुरस्य निसङ्गतिः जठराय नमः। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेमानाभ्यै नमः। मीढष्ठमशिवतमसि वो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं कट्यै नमः। ये भूतानामधिपतयो विशिखासक्कबद्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः। ये अन्नेषु विवध्यन्ति पात्रेषु पिबतो जनान् तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः। सचिरा जातवेद अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः। मानो महान्तमुतमानो अर्भकं मानभुक्षन्तमुतमानभुक्षितं मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः ऊर्भ्यां नमः। एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवत तदन्वापिनाकहस्तकृत्तिवासाः जानुभ्यां नमः। सगुं सृष्टस्य सोमपा बाहुसिद्ध्यो ऊर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपवादमानः जङ्गाभ्यां नमः। विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तो गुल्पाभ्यां नमः। ये पथां पतिरक्षय ऐलवृधा यौयुधः तेषागुं सहस्रयोजने वधन्वानि तन्मसि पादाभ्यां नमः। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वाञ्जम्बयन् सर्वाश्च यातु धान्यः कवचाय नमः। नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। तृतीयनेत्राय नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्यां याश्च ते हस्तैषवपराता भगवो वप अस्त्राय फटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः। ओं नमो भगवते रुद्रायेति नमस्कारान्यसेतु। ओं मूर्ध्यै नमः। नम नासिकायै नमः। मो मुललाटाय नमः। भं मुखाय नमः। गं कण्ठाय नमः। वं हृदयाय नमः। तें दक्षिणहस्ताय नमः। रुं वामहस्ताय नमः। द्राम्नाभ्यै नमः। यं पादाभ्यां नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। पादाभ्यां नमः। वामदेवाय नमो ज्येष्ठाय नमः। श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। ऊरुभ्यां नमः। अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। हृदयाय नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। मुखाय नमः। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्यै नमः। अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमा आत्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः। हंसाम् अंगुष्ठाभ्यां नमः। हंसें तर्जनेभ्यः नमः। हंसो मध्यमाभ्यां नमः।
हंसैम् अनामिकाभ्य नमः हंसौमिकनिष्ठिकाभ्य नमः हंसः करतलकरपृष्ठाभ्य नमः हंसामृतयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटो हंसैं कवचाय हंसौं नेत्रत्रयाय वोषटो हंसः अस्त्राय पटो भूर्भुवः सुवरोमिति दिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेतज्ञाननिर्माल्यं सोऽहं भावेन पूजयेतो हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवन्यासविदं कृत्वा ततः सम्पुटमारभेत् ॐ भूर्भुवः स्वः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रं हुवेनुचक्रं पुरोहूतमिन्द्रगस्वस्ति नो मघवादात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवः स्वः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाचशिष्ठाः यजिष्ठो वह्नितमस्सो सुशानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवः स्वः ॐ स्वगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामाम् ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवः स्वः ॐ भं असुन्वन्तमयजमानमित्यस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरुते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं ॐ निरुतदिग्भागे निरुतये नमः ॐ भूर्भुवः स्वः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविद्भिः अहेडमानो वरुणेह बोद्धुर्सगुं समान आयुप्रमोषीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवः स्वः ॐ वं आनो नियुद्भिस्यतनेभिरध्वरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्वायूयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय ॐ वायुवदिग्भागे वायवे नमः ॐ भूर्भुवः स्वः ॐ तें वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नीं ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवः स्वः ॐ रुं तमेश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं पोषाणो यदा वेदसामसद्रुधे रक्षिता पायुरदब्धस्वस्तये ॐ नमो भगवते रुद्राय रुं ॐ ईशान्यदिग्भागे ईशानाय नमः ॐ भूर्भुवः स्वः ॐ द्राम् अस्मे रुद्रामेहना पर्वतासो पुत्रहत्ये वरहूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवः स्वः ॐ यं स्योना पृथिवी भवानृक्षरा निवेशनी यच्चानः शर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवः स्वः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रं हुवेनुचक्रं पुरोहूतमिन्द्रगस्वस्ति नो मघवादात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः
ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो भयाशिष्ठाः यजिष्ठो वर्णितमस्सोऽसुचानो विश्वाद्वेषा गुंसि प्रमुग्ध्यस्मतो नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगन्धपन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषे अन्यमस्मदिच्च सातयित्या नमो देवि निरुते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निरुतदिग्भागे मुखस्थाने निरुतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धृसगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुध्यस्य तनेभिरद्धरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्वायूयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायुवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तवा मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्रुधे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय रुं ॐ ईशान्यदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो पुत्रहत्ये बरहूतौ शजोषाः यस्यंसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च
ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवीभवा वृक्षरा निवेशनी यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधो दिग्भागे पादयोस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यं स्वात्रोषि प्रचेता रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय यं ॐ भूर्भुवस्सुवरों मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ईं ॐ भूर्भुवस्सुवरों ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिगसि कविरौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों नेत्रयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसि बम्बारि रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों कर्णयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुं अवस्युरसि दुवस्वा रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ह्रूं स्यन्ध्यूरसि मार्जालीयो रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ह्रूं सम्राडस्य कृशाणु रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों बाह्वोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ह्रूं परिषद्योचिवमानो रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यें प्रतक्वासि नवस्वा रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरों कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋतधामासि सुवर्ज्योति रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों ऊरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरसि सुवर्धामा रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अजो ओस्येकपाद रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अहम् अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों पादयोस्थाने रुद्राय नमः
त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदं शत्रुतस्करजराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु मनोज्योतिर्षतामाज्यं विच्छिन्नै यज्ञगुं समिमं ददातु या इष्टा वशसो निमुचश्च ताः सन्ददामि हविषा घृतेन गुह्याय नमः अवोऽद्यग्निः समिधा जनानां प्रतिदेनुमिवायति मुषासं यह्वा इव प्रभयामुज्जिहाना प्रभानवस्यस्रतेन कमच्च नाभ्यै नमः अग्निर्मूर्धादिवक्ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सजन्वति हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वर्यो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्ट्यं दददभ्यावृस्वा शिरसे नमः ब्रह्मा आत्मन् वदसृजतां तदकामयतां समात्मना वद्येति आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै दशमगुं हूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो हवै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयता तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो हवै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयता तस्मै षष्ठगुं हूतप्रत्यशृणोतु षड्ढूतो भवतु षड्ढूतो हवै नामैषः तं वा एतगुं षड्डोतगुं सन्तं षड्डोतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयता तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो हवै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्यां चक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयता तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो हवै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतो तुं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान्नु हैनागुश्चतुर्हूतार इत्याचक्षते तस्मा शुश्रूषपुत्रानागुं हृदतमः नेदिष्टो ब्रह्मणो भवति एवं वेदाम् आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतमृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संयतमनुसयन्ति प्रायणस्तन्मे मनस्शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो हृदश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनस्शिवसङ्कल्पमस्तु सुसारधिरस्वानि वयन्मनुष्यान्ने नीयते विसुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जिविष्टं तन्मे मनस्शिवसङ्कल्पमस्तु यस्मिन् रुचः सामयजोगं स यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिज्ञश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनस्शिवसङ्कल्पमस्तु
यदत्तषष्टं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनवमाय्यं दश पञ्चत्रिगुंशतैयत्परञ्च तन्मे मनःशिवसङ्कल्पमस्तु यज्जाग्रतो धूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनःशिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनःशिवसङ्कल्पमस्तु ये नद्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनःशिवसङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनःशिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यतो सूक्ष्मतरं ज्ञेयं तन्मे मनःशिवसङ्कल्पमस्तु एकाश दशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनःशिवसङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निसित्तेष्टकास्तगुं शरीरं तन्मे मनःशिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनःशिवसङ्कल्पमस्तु यस्त्यैतं धीरा आपुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुतुमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनःशिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनःशिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीशस्तन्मे मनःशिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामादर्वैश्च तन्मे मनःशिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनःशिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनःशिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनःशिवसङ्कल्पमस्तु गोभिर्जुष्टन्दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनःशिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता आतु तन्मे मनःशिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनःशिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यका नीलकण्ठं त्रिनेत्रं च तन्मे मनःशिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवत विश्वतस्पातु सम्बाहुभ्यान्नमतिसम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनःशिवसङ्कल्पमस्तु चतुरो वेदानधीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनःशिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनःशिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वदेप्यतरं मोतमातरं प्रिया मानस्तनुवो रुद्रं रीरिषस्तन्मे मनःशिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनःशिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मेडुष्टमाय तव्यसे वोचे मचन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुद्ध्निया उपमा अस्य विष्टाः सतश्च योनिमशतश्च विवस्तन्मे मनःशिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु
या आत्मदा बलदा यस्य विश्व उपासते पशिशय्यस्य देवाः यस्य छायामृतय्यस्य मृत्युः कस्मै देवाय हविषा विदेम तन्मे मनस्सिव सङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सुयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनस्सिव सङ्कल्पमस्तु गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीम् ईश्वरेघुं सर्वभूतानां तां यो बह्वये श्रियं तन्मे मनस्सिव सङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवञ्च तत्तुल्यं तन्मे मनस्सिव सङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनस्सिव सङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातो स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतत्वशेषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वउदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वङ्ग्यक्रामतो शासनानशने अभिं तस्माद्विराडजायता विराजो अधिपूरुषः स जातो अत्यरिच्यता पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीराज्यं ग्रीष्म यद्मशरद्धविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अवध्नन् पुरुषं पशुं तैयज्ञं बरीषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायुव्यानु आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामान्यजज्ञरे चन्दागुं च जज्ञरे तस्मात् युजुस्तस्मादजायतां तस्मादस्वा अजायन्ता एके चोभया ततः गावोह जज्ञरे तस्माज्जाता अजावयः यत्पुरुषं यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावोरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीतु बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः पद्यागुं शूद्रो अजायतां चन्द्रमा मनसो जातः चक्षो सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशश्रोत्रातु तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारा चक्रप्रविद्वान् परिचश्चतस्रः तमेवं विद्वानमृतः भवति नान्यः पन्थ अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषसूक्तगुं शिरसे स्वाहा ॐ अद्भ्यः सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधिं तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः
नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देव असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिन्व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणगुंसिखायै वषट् ॐ आशुस्सिशानो वृषभो न युध्नो घना गणः क्षोभनर्षर्षणीनां सङ्क्रन्दनो निमिषयेकवीरस्य तगुंसेन अजयः साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्यवनेन दृष्णुना तदिन्द्रेण जयतसः सहद्वैयुधो नरहिषु हस्तेन वृष्णाम् सहिषु हस्तैः सनिसङ्गिविर्वसे सग्स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टसिः सोमपा बाहुसिद्ध्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसा यमगुं स जाता अनुवीरयद्वमिन्द्रगुं स कायोऽनुसगुं रबध्वं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सह मानवुग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रदमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाषाढयुध्योऽस्माकगुंसेन अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानामरुतागुंस्यद्दवुग्रं महामनसां भुवनच्यवानां घोषो देवानां जयतामुदस्थातु अस्माकमिन्दः समृतेषु द्वसे स्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा हवता हवेषु उद्दर्शयमघवन्नायुधान्युः सत्त्वनां मामकानां महागुंसीम् उद्वृत्रहन् वाजिनान्युद्रदानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वनादृश्या यदा सदा अवसृष्टा परापतशरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्तां पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिका इव इन्द्रो नस्तत्र पुत्रः विश्वः शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्तं यदप्रतिरदं द्वितीयो होतान् वाह प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो अनभिजितमेवाभिजयति दशच्चं भवति दश अक्षरा विराट् विराजेमौ लोकौ विधृत्या वनयोर्लोकयोर्विधृत्या अदो दश अक्षरा विराडन्नं विराट् विराज्येवान्नाद्ये प्रतितिष्ठस्य तदिव वा अन्तरिक्षमन्तरिक्षमिवाग्निद्रमाग्निद्रे ॐ नमो भगवते रुद्राय आशुस्सिशानो अप्रतिरथं कवचायहुम् ॐ प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्यास्मस्तेभ्यः कमकरं पशूनागुं शर्माचि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीयाय तस्थ आकुस्ते रुद्रपशुस्तञ्जुषस्त्वैषसे रुद्रभागः सहस्रस्राम्बिकयां तञ्जुजस्व भेषजङ्गवेश्वाय पुरुषाय भेषजमधो अस्मभ्यं भेषजगुंसु भेषजय्यदा सते सुगं मेषाय मेष्या अवाम्बरुद्रमदिमह्यवदेवन्त्रयम्बकं यदानः श्रेयसक्करद्यदानो वस्य सक्करद्यदानः पशुमतः करद्यदानो व्यवसाय यातु
त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवत तदन्वापिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपति जाता एव प्रजा रुद्रान्निर्वधयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान्निर्वधयते एककपाला भवन्ति एकदैव रुद्रन्निर्वधयते नाभिगारयति अभिगारयेतु अन्तरवचर्णगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ते तद्यरुद्रस्य भागधेयं इमान् दिशयन्ति एषा वै रुद्रस्य दिको स्वायामेव दिशि रुद्रं निर्वधयते रुद्रो वा अपसृकाय आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्यन्द्विष्यात् यमेव द्वेष्ठितमस्मै पशुन्निर्दिशते यदि न द्विष्यातु आकृस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पदे जुहोति एष वा अग्नीनां षड्विशो नाम अग्निवत्येव जुहोति मध्यमेन पर्णेन जुहोति सृग्वेष अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वधयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसा तया वा एष हिनस्ति यगुं हिनस्ति तयैवैनगुं सहशमयते भेषजङ्गवयित्याह यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अम्बरुद्रमतिमहीत्याह आशिषमेवैतामासास्ते त्र्यम्बकयजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ते भगस्सलीप्सन्ते मूते कृत्वा सजन्ते यदा जनय्यते वसङ्करोति तादृगेव ततो एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ते अपः परिषिञ्चते रुद्रस्यान्तरहित्यै प्रवायेते स्माल्लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यं चिरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति बिभ्राट् बृहत् पिबतु सोम्यै मद्वा यद्दद्यज्ञपतावविहृतम् वातजूतो यो अभिरक्षतित्मना प्रजा पुपोष पुरुदा विराजति ओ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् ॐ त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयस्त्वं पूषा विदतः पाशिनुत्मना आवो राजानमद्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होतानि ससादा यजीयानुपस्ते मातुः सुरबाहुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुरागासुरभिर्वसानो भद्रामकर्देवहोतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्वीरुदः समञ्जन्नं सद्यो जज्ञानो विहीमिद्दो अक्यदा रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सौभगानि तद्रे पावके क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि तद्रे पावके तुभ्यन्ता अङ्गिरस्तम विश्वा सुक्षितय पृथको अग्ने कामाय ये मिरे अस्यामतङ्कमग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम् अस्यामवाजमविवाजयन्त्योऽस्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्ठभारताग्ने द्युमन्तमाभराम्
वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्थ अजरेभिर्नानदद्भिर्यविष्ठः यः पावकः पुरुतमः पुरूणिपृदोऽन्यग्निरनुयाति बर्वन् आयुष्टे विश्वतो दददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्वगुं सुवामिते आयुड्ड अग्ने हविषोषुषाणो घृतप्रतीको घृतयो निरेधिं घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षिताधिमम् तस्मै ते प्रतिहर्यतो जातवेदो विचर्षणे अग्ने जनामि सृष्टितिं देवस्पर्धिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सुर्मणा अजस्रमिन्दानयेनञ्जलते स्वाधीः शुचिपावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रिये रुचानः अग्निरमृतो अपवद्वयोभिर्यदेनन्द्यौरजनयः सुरेताः आयदिशे नृपतिन्तेज आनुःशुचिरेतो निषक्त्यन्ध्यौरभीके अग्निस्यर्दमणवद्यैयूवाणग्स्वादयन् जनयः सोदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्ने रायो ऋतमस्य प्रभूतौ भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः उक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सोनो अस्यद्मसद्वा चक्रे अग्निर्जंसाज्यमान्नं सत्वन्नवोर्जसनवोर्जन्धाराजेवजेर्वृक्षेक्षेष्यन्तः अग्न आयोगुंसि पवस आसुवोर्जमि सञ्चनः आरे भादस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्छः सुवीर्यं ददत्पोषगुं रयिं मयीं अग्ने पावकरोषिषा मन्द्रया देवजिह्वया आदेवान् वक्षियक्षिषां सनपावकदीदिवोऽग्ने देवागुं इहावः उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः सुशिर्विप्रः सुशिक्कविः शुचिरोचत आहूतः उदग्ने सुसयस्तव शुक्राभ्राजन्त ईरते तव ज्योतिगुष्यच्छयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतपासिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्दा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसास्त्रयो विगुंसेषु श्रयध्वं त्रयोविगुंसाश्चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयध्वं
द्वात्रिगुंसास्त्रयस्त्रिगुंसेशस्रयध्वं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवत्मानवुत्तरसत्त्वानः यत्कामयदञ्जुहोमि तन्मे समृध्यताम् वयज्ञस्यामपतयोरयीनां भूर्भुवस्व स्वाहा ओ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय फटो भूर्भुवस्सुवरोमिति दिग्बन्धः आगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिर्धुरो न सतो नु सद्वरसदतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमकुचरो गिरिष्ठाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वां त्रयम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वदा तमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गद्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां तस्मै देवाय हविषा विधेमां वरसा नमः ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां सरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुद्निया उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवह दृष्ट्या नमः ॐ महीध्यौ पृथिवी च न यमै यज्ञं विमिक्षतां विपृता नो भरीमभिः मनसा नमः ॐ उपस्वासज पृथिवीमुदध्यां पुरुत्रा ते मनुतां विष्टितं जगतु सदुन्दुभे सजोरिन्द्रेण देवैर्दोराद्दवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्नेन यसुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नमभुक्तिं विधेमां पद्भ्यां नमः ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्यास्ते स्वाहा याते अग्नेयासया रजासया हरासया तनुर्वरिशिष्ठा गह्वरेष्ठोग्रं वचो अपावदीं त्वेषं वचो अपावदीगुं स्वाहा कराभ्या नमः ॐ यमै यमप्रस्तरमाहि सेदाङ्गिरोभिप्युत्रुभिः संविधानः आत्वा मन्त्र आकविशस्तावहं त्वेनाराजन् हविषामादयस्व कर्णाभ्या नमः उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते ॐ शान्तिः शान्तिः शान्तिः।